त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधम् त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्यामहादानं तिलपर्वतकोटयः काञ्चनं शीलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वर नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च सन्तानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रञ्च आयुतं शिवपूजनम् कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणम् शालग्रामेषु विप्राणाम् तटाकम् दशकूपयो यज्ञकोटिसहस्रश्च एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एक बिल्वम् शिवार्पणम् बिल्वानाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोरपापसंहारम् एकबिल्वम् शिवार्पणम् सहस्रवेद ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एक शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनम् तथा अनेकजन्म पापानि एकबिल्वम् शिवार्पणम् बिल्वाष्टकमिदम् पुण्यम् यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वम् शिवार्पणम्